गणतान्त्रिकसंयुतेः विरोधे उत्थापितः अविश्वासप्रस्तावः असफलः। प्रधानमन्त्री नरेन्द्र मोदी मणिपुर हिंसाम् आलक्ष्य दुःखं व्यक्तवान्। सः उक्तवान्, शान्तिसूर्यः अवश्यम् उदेष्यति। देशवासिनः राज्ये शान्तिं सुनिश्चेतुं सम्मिल्य समाचरिष्यन्ति कार्याणि। प्रधानमन्त्री विपक्षिदलानां संयुतिं दर्पसंयुतित्वेन उक्तवान्। प्रधानमन्त्रिणा कथितं, तेषां कृते देशादधिकं दलस्य महत्त्वं। जनानां बुभुक्षा चिन्तापेक्षया महत्त्वाधायिनी अस्ति सत्ता। संसदः प्रावृट् सत्रस्य अद्य अन्तिमं दिनमस्ति। लोकसभायाम् उपस्थापयिष्यते जीएसटी विधि संशोधन सम्बद्धं विधेयकम्। राज्यसभायां तावत् अवशिष्टानि विधायि कार्याणि पूरयिष्यन्ते। दिल्ल्याम् अद्य सांसदानां प्रतिगृहं त्रिवर्णध्वजाख्या द्विचक्रिका यात्रारम्भः। उपराष्ट्रपतिः हरितध्वजं प्रदर्शयिष्यति। ऑगस्ट मासस्य 13तः 15 दिनाङ्कं यावत् देशे प्रवर्तयिष्यते अभियानमेतत्। निजगृहेषु त्रिवर्णध्वजानाम् उत्तोलनाय देशवासिनः प्रोत्साहयिष्यन्ते। भ्रष्टाचारोन्मूलनाय कोलकाता नगरे G20 समवाय देशानां मन्त्रणा प्रवर्तमाना अस्ति। भ्रष्टाचाररोधि कार्यकारी समूहस्य एषा मन्त्रणा अद्य अवसानताम् इति। उत्तराखण्डस्य अनेकेषु जनपदेषु ऑगस्ट मासस्य 14 दिनाङ्कं यावत् रक्तनारङ्गवर्णीया सञ्चेतना प्रकाशिता। उत्तरप्रदेश बिहार हिमाचल समेतेषु पूर्वोत्तरराज्येषु अपि अतिवृष्टेः सम्भावना। अपि च एशियन हॉकी चैंपियंस ट्रॉफी इत्येतस्याः प्रतियोगितायाः उपान्त्यचक्रीयाः स्पर्धाः अद्य खेलिष्यन्ते। प्रथमे द्वन्द्वे भारत जापान मध्ये, द्वितीये द्वन्द्वे च मलेशिया दक्षिण कोरिया मध्ये खेलिष्यते स्पर्धाद्वयम्। अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। मणिपुरे शान्तिसूर्यः अवश्यम् उदेष्यति इति प्रधानमन्त्री नरेन्द्र मोदी सविश्वासम् उक्तवान्। विपक्षपक्षतः समानीतम् अविश्वासप्रस्तावम् अधिकृत्य उत्तरन् प्रधानमन्त्री मोदी मणिपुर प्रकरणे उक्तवान् यत् मणिपुरं नवेन आत्मविश्वासेन समम् उत्कर्षतां प्राप्स्यति। अवधेयं यत् सदने मोदी प्रशासनस्य विरोधे समानीतः अविश्वासप्रस्तावः गतदिने असफलः संसिद्धः। सदनेन कांग्रेस सांसदस्य गौरव गोगोई इत्येतस्य एषः प्रस्तावः ध्वनिमतेन निराकृतः। प्रधानमन्त्री मोदी चर्चां प्रत्युत्तरन् मणिपुर प्रकरणे विपक्षस्य राजनीतिं कठोरतया उत्तरितवान्। प्रधानमन्त्री मोदी मणिपुरवासिनः विशेषतया महिलाः सविश्वासम् उक्तवान् यत् देशस्य संसत् च तैः सह स्थितः अस्ति। प्रधानमन्त्री उक्तवान् यत् मणिपुरे न्यायालयस्य निर्णयः समागतः येन एषा गम्भीरा स्थितिः समुत्पन्ना। मणिपुरे जायमानाः अपराधघटनाः अक्षम्याः सन्ति। दोषिणः विरुध्य कठोराचरणप्रवर्तनाय केन्द्रेण राज्यप्रशासनेन च प्रयासाः विधीयन्ते। प्रधानमन्त्री मोदी उक्तवान् यत् पूर्वोत्तरराज्यानि भारतस्य अभिन्नाङ्गानि सन्ति। प्रधानमन्त्री कथितवान् यत् तदीय शरीरस्य प्रतिकणं प्रतिपलं च देशवासिभ्यः समर्पितमस्ति। अवधेयास्पदमस्ति यत् प्रधानमन्त्रिणः प्रत्युत्तरानन्तरं सदने अविश्वासप्रस्तावम् आलक्ष्य मतदानं समाचरितम्। प्रस्तावः च ध्वनिमतेन निराकृतः सञ्जातः। ह्यः लोकसभायां सम्पूर्णः विपक्षः प्रधानमन्त्रिणः मोदिनः लक्ष्ये आसीत्। विपक्षस्य कृते दलं देशात् उपरि अस्ति, तेषां रुचिः जनानां क्षुधायाः अपेक्षया शासने अधिका अस्ति इति प्रधानमन्त्री प्रोक्तवान्। विपक्षस्य कृते देशात् दलम् एव बृहत्तरम् अथ कांग्रेस इत्यस्मिन् दले तु देशस्य विश्वासः एव नास्ति इति प्रधानमन्त्री आक्षिप्तवान्। सः कांग्रेस दलविरुद्धं वंशवादस्य शासनवादस्य च आरोपं विहितवान्। आतंकवादस्य अग्नौ कश्मीर क्षेत्रं प्रज्वलितमस्ति, किन्तु कांग्रेस दलं कश्मीरीयेषु जनेषु न विश्वसिति इति प्रधानमन्त्री दलम् एतत् तर्जितवान्। सः अवदत् यत् कांग्रेस दलं पृथक्तावादिनां पाकिस्तानस्य च ध्वजं वहत् तत्र एव विश्वसिति इति।
प्रधानमन्त्रिणा उक्तं यत् यदा भारतेन आतंकवादस्य उपरि लक्ष्यपरः प्रहारः कृतः आसीत् तदा कांग्रेस दलेन तु भारतीयसेनायाः पराक्रमविषये अपि विश्वासः न कृतः आसीत्। कांग्रेस दलं भर्त्सयन् प्रधानमन्त्री अवदत् यत् दलस्य नीतिः नास्ति, इच्छाशक्तिः नास्ति, दृष्टिः नास्ति, वैश्विकार्थिक व्यवस्थायाः भारतस्य अर्थव्यवस्थायाः च अवगमनं नास्ति इति। सः अवदत् यत् 5 वर्षेभ्यः पश्चात् यदि विपक्षः पुनः अविश्वास प्रस्तावम् आनयति तदा देशः विश्वस्य तृतीय बृहत्तमार्थव्यवस्थात्वेन स्यात् इति। यद्यपि प्रधानमन्त्रिणः प्रत्युत्तरकालस्य अन्तिमे क्रमे विपक्षः सदनात् बहिर्जातः आसीत्। अविश्वास प्रस्तावस्य विषये प्रधानमन्त्रिणः उत्तरस्य अनन्तरं संसदीय कार्यमन्त्री प्रह्लाद जोशी इत्यनेन कांग्रेस नेतुः अधीर रंजन चौधरी इत्यस्य विरुद्धं लोकसभायां प्रस्तावः कृतः यत् यावत् विशेषाधिकार समितेः प्रतिवेदनं न आगच्छति तावत् तस्य सदनात् निलम्बनं न स्यात् इति। एषः प्रस्तावः तावत् ह्यः स्वरमतेन पारितः अपि। एवं अविश्वास प्रस्तावे चर्चायां प्रधानमन्त्रिणः मोदिनः विषये अपशब्दानां प्रयोगं कृत्वा अधीर रंजनः सदनात् साम्प्रतं निलम्बितः अस्ति। पूर्वं कांग्रेस दलीयाः सदस्याः तस्य सहयोगिदलानि च सदनात् बहिः अगच्छन्। प्रस्तावानुसारं विशेषाधिकार समितेः प्रतिवेदनं न प्राप्यते तावत् कांग्रेस नेता चौधरी सदनस्य कार्यजाततः निलम्बितः एव तिष्ठति। अलोकतान्त्रिकं दुर्भाग्यं च एतत् प्रकरणम् इति तावत् कांग्रेस दलेन उक्तमस्ति। Leader of the Congress party, sir, every time whenever the honorable Prime Minister speaks, whenever other minister speaks, whenever they reply, whenever there is a debate, every time deliberately he tries to disturb, sir. A habitual ho gaya, sir. It has become a habitual and it is most unfortunate. In spite of repeated requests, repeated warning from the chair also, he has not improved himself. हर समय ऐसे व्यवहार करते हैं, इसलिए तो मैं एक रेजोल्यूशन मूव करता चाहता हूं आपकी अनुमति से, दैट दिस हाउस हैविंग टेकन द सीरियस नोट ऑफ द ग्रॉस डेलिबरेट एंड रिपीटेड मिसकंडक्ट ऑफ श्री अधीर रंजन चौधरी इन अटर डिसरिगार्ड टू द हाउस and the authority of chair, resolve that the matter of the misconduct of Sri Adhir Ranjan Chaudhary be referred to Committee of Privileges of the House for the further investigation and report to the House, and Sri Adhir Ranjan Chaudhary be suspended from the service of the House till the Committee of the Privilege submit its report. अद्य संसदः प्रावृट् सत्रस्य अन्तिमः दिवसः अस्ति। ऐषमः केन्द्रीय वस्तु सेवाकर संशोधन विधेयकम् अद्य लोकसभायां चर्चायै अभ्युपगमनाय च प्रस्तावितं भविष्यति। अथ ऐषमः एकीकृत वस्तु सेवाकर संशोधन विधेयक विषये अपि चर्चा अत्र सम्भाव्यते। एतेन सह अपराह्ने निजी विधेयकानि सूचीबद्धानि सन्ति। अपरत्र उच्चसदने अर्थात् राज्यसभायां प्रश्नकालं शून्यकालं च समेत्य अपराह्ने निजी विधेयकेभ्यः समयः प्रदत्तः अस्ति। इतः पूर्वं ह्यः विपक्षोत्पादित कोलाहलवशात् राज्यसभायां औषधालय संशोधन विधेयकं कथञ्चन अभ्युपगतं जातम्। विधेयकेन औषधशास्त्रस्य अभ्यासस्य औषधशास्त्रस्य व्यवसायस्य च नियमनं कृतमस्ति। अथ एतत् विधेयकं जम्मू कश्मीर युवभ्यः औषध व्यवसाये पञ्जीकरणस्य अवसरम् अपि प्रददाति। एतेन सह मुख्य निर्वाचनायुक्तस्य च नियुक्तिसेवा कार्यकाल सम्बद्धं विधेयकमपि प्रस्तुतम् अभवत्। स्वातंत्र्य दिवसीय समारोहात् पूर्वम् अद्य राष्ट्रिय राजधानी क्षेत्रे आयोजितायां त्रिवार्णिक यात्रायां केन्द्रीय मन्त्रिणः सांसदाः च भागं ग्रहीष्यन्ति। उपराष्ट्रपतिः जगदीप धनखड़ वर्यः प्रगति मैदान स्थलतः त्रिवार्णिक द्विचक्रिकाक्रमं हरितध्वज प्रदर्शन पुरस्सरं प्रवर्तयिष्यति। केन्द्रीय संस्कृति मंत्री जी किशन रेड्डी उक्तवान् यत् यात्रा एषा दिल्ल्याः प्रगति मैदान स्थलतः कर्तव्य मार्गं प्रति नेष्यते इति।
प्रधानमंत्री नरेंद्र मोदी जनान् अगस्त मासिकेषु 13, 14, 15 दिनाङ्केषु स्वस्वगृहेषु त्रिवर्णिकध्वजस्य उत्तोलनाय आग्रहं कृतवान् अस्ति। अवधेयमस्ति यत् स्वतन्त्रतायाः अमृतमहोत्सवस्य अन्तर्गतं देशे प्रतिगृहं त्रिवर्णिकध्वजः इत्येषः कार्यक्रमः आयोजयिष्यते, यस्मिन् जनाः स्वस्वपरिसरेषु ध्वजोत्तोलनाय प्रोत्साहयिष्यन्ते। जनानां हृदयेषु देशभक्तिभावना प्रवर्धनम् अथ महतः राष्ट्रस्य निर्माणे योगं दत्तवतां महापुरुषाणां स्मरणमात्रम् एतस्य विशेषाभियानस्य उद्देश्यम् अस्ति। गतवर्षे एतद् अभियानं महत् साफल्यम् अवाप्तम् आसीत्, यत्र कोटिशः परिवाराः स्वगृहेषु त्रिवर्णिकध्वजस्य उत्तोलनं कृतवन्तः। 6 कोटिजनाः च त्रिवर्णिकध्वजस्य अन्तर्जालस्थले स्वच्छायाचित्राणि अपि उपस्थापितवन्तः आसन्। प्रधानमन्त्रिणः नरेंद्र मोदिनः आह्वानानुगुणं देशाय स्वप्राणान् अर्पितवद्भ्यः वीरेभ्यः श्रद्धाञ्जलिं समर्पयितुं राष्ट्रव्यापी मेरी माटी मेरा देश इत्याख्यम् अभियानं प्रारब्धम् अस्ति। अस्य अभियानस्य अन्तर्गतं देशे सर्वत्र विशेष कार्यक्रमाः आयोज्यमानाः सन्ति। अस्मिन् क्रमे उत्तरप्रदेशस्य प्रयागराजस्य शहीद चन्द्रशेखर आजाद पार्क इत्यत्र मेरी माटी मेरा देश इत्येतस्य कार्यक्रमस्य अन्तर्गतं राज्य संस्कृति विभागेन क्षेत्रीयाभिलेखागारेण च हुतात्मनां गाथाः आश्रित्य प्रदर्शनी विशेषः आयोजितः। कोलकातायां G20 इत्येतस्य भ्रष्टाचार निरोधि कार्यकारी समूहस्य तृतीयोपवेशनस्य अद्य अन्तिमः दिवसः अस्ति। त्रिदिवसीये एतस्मिन् उपवेशने G20 इत्येतस्य समूहस्य सदस्यानां 10 आमन्त्रितदेशानां विभिन्नान्ताराष्ट्रिय संघटनानां च 54,100 प्रतिनिधयः प्रतिभागितां समाचरन्ति। एतदनन्तरं श्वः मन्त्रिस्तरीया महत्वपूर्णा मन्त्रणा आयोजयिष्यते, यस्याः अध्यक्षतां केन्द्रीय कार्मिक लोक प्रतिदेवना राज्यमन्त्री जितेन्द्र सिंहः करिष्यति। उपवेशने भ्रष्टाचार विरोधी मन्त्रिस्तरीयोपवेशनम् अस्ति। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।